श्री परमात्मने नमः। वागर्थाविव सम्पृक्तौ वागर्था प्रतिपत्तये जगत्पितरौ वन्दे पार्वती परमेश्वरौ। नमांसि भूयांसि सर्वेभ्यो गुरुभ्यो मित्रेभ्यश्च। नाम्ना स्वप्नाराणी राउत। अहं केन्द्रीयसंस्कृतविश्वविद्यालय श्रीरणवीरपरिसरे शिक्षाशास्त्रविद्याशाखायां प्रथमवर्षे अध्ययनरता अस्मि। मम कक्षा अनुक्रमाङ्कः वर्तते 970। अस्माकं पाठ्यक्रमः द्वितीयपत्रं भवति अधिगमविकासयोः मनोविज्ञानः इति चतुर्थ अन्वितिः। मम विषयः भवति बुद्धिः सम्प्रत्यय तस्य प्रकारस्य इति विषये किञ्चित् वक्तुम् इच्छामि। विविधेषु जीवेषु मानवे बुद्धिकारण एव श्रेष्ठ मन्यते। बुद्धिरेव मानव पशुभ्यः पृथक् करोति। मानवस्य अनन्य एतस्य योग्यतायाः विषये परिज्ञानस्य प्रयासः आदिकालात् प्रचलितः वर्तते। विश्ववाङ्मयेषु पुरातने भारतीयवाङ्मये अपि बुद्धिसन्दर्भे प्रभृतेः विचारः प्रस्तुतः वर्तते। भारतीयदर्शने बुद्धिः प्रकृतविकासस्य प्रथमचरणं महत्रूपेण निरूपितं वर्तते। महत्तत्त्वे बुद्धि अहङ्कारं मनस्तस्य तत्त्वानि निहितानि सन्ति। महत्तत्त्वम् एव मनोविकासरूपा बुद्धिरिति कथ्यते। बुद्धिः स्मृतिसंस्कारः विद्यते। बुद्धिः अन्तःकरणस्य अङ्गरूपेण अपि मन्यन्ते। एषा सङ्कल्पविकल्पशक्तिरूपेण वर्णिता अपि वर्तते। इयमेव निश्चिता आत्मिका शक्तिरपि कथिता वर्तते। बुद्धिः शास्त्रेषु त्रिधा विभाज्यते। प्रथमः सात्विकी बुद्धिः, द्वितीयः राजसी, अनन्तरं तामसी बुद्धिः चेति। आदिशङ्कराचार्यपादस्तु ज्ञानं बुद्धिवृत्तिः इति मन्यन्ते। अत एव ते वृत्तिम् इति प्रतिपादितवन्तः। शास्त्रेषु बुद्धिविवेकरूपिता कथिता। बुद्धेः प्रकृतिः किं? साम्प्रतिकयुगे बुद्धिर्ज्ञानरूपा मन्यते। एतेषा अनुमिता ज्ञानशक्तिरूपेण अपि स्वीक्रियन्ते। यतो ज्ञानं प्रत्यक्षरूपेण नैव भवति, प्रत्युक्तक्रियाभिः व्यवहारैश्च जायते। यदा काश्चन बालकः स्वकीयं पाठ्यविषयम् अन्येभ्यः शीघ्रम् अवगच्छति तर्हि स बुद्धिमान् इति कथ्यते। यस्य समस्यायाः शीघ्रसमाधानं शक्नोति स अपि मेधावी इति मन्यते। एवं दैनिकैः निरीक्षणैः बुद्धिः एतादृशमानसिकक्षमतारूपेण मन्यते यस्याः अभिव्यक्तिः जीवनस्य विविधेषु सन्दर्भेषु भवति। मनोविज्ञानशास्त्रे कृतभूरिपरिश्रमेण रायल् महोदय प्रतिपादितं यत् बुद्ध्याः कस्यचित् गुणस्य बोधः न भवति, प्रत्युत एतयाः प्रवृत्तेः सूचना एव प्राप्यते। इदानीं व्यवहार अध्ययनसन्दर्भे बुद्धिः अनन्ययोग्यतारूपेण मन्यते। एषा वैयक्तिकभिन्नतायाः कारणभूतः वर्तते। मनोवैज्ञानिकाः बुद्धिर्व्याख्याः प्रायस्य एतस्य सम्बन्धः शिक्षणेन, अधिगमेन, व्यक्तित्वेन च स्वीक्रियन्ते। व्यक्तिः भौतिक, सामाजिक, सांस्कृतिकस्य परिवेशः तस्य बुद्धिः पोषयति। एवं स्वकीयविकासस्य विविधासु शैशव बाल्यावस्था आदिषु जनाः अधिगमस्य कौशल्यस्य च अर्जनं कुर्वन्ति। बुद्धेः परिभाषा किं? बुद्धिर्हि मानवस्य मूर्तयोग्यता वर्तते। यद्यपि बुद्धेः परिभाषा दुष्करा वर्तते, तथापि वैज्ञानिकाः एतस्य विविधा परिभाषाः प्रस्तुतवन्तः। अधिगमयोग्यतासम्बन्धिनः परिभाषा एतेषु बुद्धिः ता परिभाषा समागच्छन्ति। तासु बुद्धिः अधिगमस्य योग्यतारूपेण निरूपिता वर्तते। एतस्य टर्न् महोदयः मतेन बुद्धिः परिभाषा अमूर्तचिन्तनस्य क्षमता एव बुद्धिः। टर्न् महोदयेषु नूतनासु दशासु स्वचिन्तनक्षमतासु स्वव्यवस्थितकरणस्य योग्यता एव बुद्धिः इति निरूपितवन्तः। तदनन्तरं बुद्धिः भेदः। बुद्धिः परिज्ञानं व्यवहारमाध्यमेन भवति। कस्यापि जनस्य का व्यवहारं यत् स कियत् बुद्धिमान् वर्तते इति विद्युद्भिः बुद्धिमता प्रकृतिम् अवलोक्य बुद्धिर्भेदा कृता वर्तन्ते। बुद्धिः त्रिविधा वर्तते: मूर्तबुद्धिः, अमूर्तबुद्धिः,
तदनन्तरं सामाजिकबुद्धिश्चेति मूर्तबुद्धि कङ्क्रीट् इण्टेलिजेन्स् इति आङ्ग्लभाषायाः वदति। मूर्तः बुद्धिः व्यावहारिकबुद्धिः इत्यपि कथ्यते। मूर्तवस्तूनां विषये चिन्तनं तथा च आवश्यकता अनुरूपं तस्मिन् परिवर्तनसम्प्रतिनां विधीयते। एतादृशयोग्यता कुशले मूर्तिकारे अभिनयम् अनन्तरं च स्पष्टता अवलोक्यते। तासु हस्तकलासु मूर्तबुद्धिः आवश्यकता भवति। मूर्तबुद्धिः प्रदर्शनं बालानां व्यवहारे भवति। विद्यालयेषु केचन बालकाः हस्तकलाया नैपुण्यं, केचन तु शैथिल्यं प्रदर्शयन्ति। एते सर्वे मूर्तबुद्धिः विद्यमानं सूचयति। तदनन्तरम् अमूर्तबुद्धिः एतस्य अन्ये नाम सैद्धान्तिकबुद्धिः इति वर्तते। पाश्चात्यवैज्ञानिकमतानुसारम् एतस्य अन्यं नाम सैद्धान्तिकबुद्धिः अपि वर्तते। अस्य तात्पर्यम् अमूर्तानां तत्त्वानां विषये चिन्तनस्य क्षमता एव अमूर्तबुद्धिः इति उच्यते। वयं जानीमः यत् जगत् अस्मिन् सर्वेषु जनेषु क्षमता अनेन समाना नैव भवति। प्रायः दार्शनिकेषु, लेखकेषु, कविषु च अमूर्तबुद्धिः स्फुटः प्राप्यन्ते। थर्ण्डैक् महोदय मतानुसारं मानवेषु बुद्धेः अमूर्तचिन्तन अवस्था कल्पनायाः अथवा सांवेगिकमानसिकयोग्यतायाः स्वरूपमेव अमूर्तबुद्धिः इति कथिता। बुद्धेः तृतीयभेदः थर्ण्डैक् मतानुसारेण सामाजिकबुद्धिः इति वर्तते। इयं बुद्धिः विविधपरिस्थितिषु व्यक्तेः, सामाजिकजनैः तथा च सामाजिक अभियोजने साहाय्यं करोति। पाश्चात्यमनोवैज्ञानिकः मन्यन्ते यत् विद्यालयः बालकेषु सामाजिकबुद्धेः विकासाय महत्त्वपूर्णस्थानं भवति। तेषां मते सामाजिकबुद्धियुक्तानां मानवाः उत्तमसमाजसेवकाः, उत्तमनेतारः भविष्यन्ति। इति अवसरे अहं विरमामि। धन्यवादः।